तो आचरण करो। ओम सवितर्तुवितानि तदासुव यद्भद्रं तन्नवासुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् मुनित्रयं नमस्कृत्य विभक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते नमः पाणिनिकाध्यायन पतञ्जलिभ्यः सिद्धविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। मन्यः अस्माभिः गते पाठे यद् पठितं तद् सकृत् स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य त्रयस्त्रिंशः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः अभूत्। तत्र आदौ तावत् अ, दिवा विभः इत्यादि सूत्रे लिपि लिबि इति शब्दाभ्याम् आरम्भः कृतः। तत्र लिपि लिबि शब्दौ पर्यायवाचकौ भवतः, अतः लिपिकरः लिपिकरः इति उदाहरणं च तत्र साधितम्। ततः संख्यावाचकस्य शब्दस्य अत्र अर्थः पठितः एककरः द्विकरः इति। ततः कस्कादित्वात् हस्करः इति च साधितम्। नित्यं समासेनोत्तरपदस्थस्य इति तत्र षत्वं भवति, अतः धनुष्करः अरुष्करः इत्यादीनि उदाहरणानि भवन्ति इति विस्तरेण चर्चितम्। वार्तिकं पठितं किं यत् तद् बहुषु क्रियोजविधानम् इति। अनेन वार्तिकेन टप् प्रत्ययस्य बाधं कृत्वा अच् प्रत्ययस्य विधानं कृतं। तस्मात् किङ्करा यत्करा तत्करा इत्यादीनि उदाहरणानि साधितानि। एतेषु च हेत्वादिषु अर्थेषु टप् प्रत्ययस्य बाधः अस्माभिः दृष्टः। ततः हेत्वादौ टं बाधित्वा परत्वात् अच् इति तत्र उक्तम्। पुंयोगे तु किङ्करी इति शब्दः भवति यदा तत्र अ, पुंयोगादाख्यायाम् इत्यनेन सूत्रेण तत्र ङीष् भवति। एतत् सर्वम् अस्माभिः विस्तरेण विचारितम्। अद्य एतावान् विषयः गते पाठे प्रवृत्तः। एषः त्रयस्त्रिंशः पाठः आसीत्। इदानीं पूर्वकृदन्तप्रकरणस्यास्य चतुस्त्रिंशः पाठः अस्माकं क्रमे आरब्धः भवति। आम्, इदानीम् अग्रे सूत्रमत्र पठनीयम् अस्ति। सूत्रं भवति, आम्, वयं टप् प्रत्ययस्य प्रकरणे एव स्मः। चरेष्टः इत्यतः टप् प्रत्ययस्य यात्रा आरब्धा अस्ति खलु, तत्रैव वयं स्मः। अतः तत्रैव इदानीम् अग्रे सूत्रं यदुच्यते तद्भवति कर्मणि भृतौ इति। कर्मणि इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। भृतौ इति तत्र भृतौ इत्यपि सप्तमी विभक्तेः एकवचनान्तमेव भवति। चरेष्टः इत्यतः टः इति अनुवर्तते, किञ्च
कर्मण्यण् इत्यतः कर्मणि, सुपि स्थः इत्यतः सुपि, धातोः प्रत्ययः परश्च एते अन्यान्य अधिकाराः अपि अत्र सम्बद्धाः भवन्ति इति ज्ञातव्यम्। तर्हि सूत्रस्य अर्थं पश्यन्तु। मूले एव कृतवान् अस्ति। कर्म शब्दे उपपदे, अत्र कर्मणि भृतौ नाम अत्र कर्तुरीप्सिततमं कर्म इति एतेन उक्तं यत् कर्म तत्र न विवक्षितम्। किमर्थं न विवक्षितम्? कथमयमर्थः ज्ञायते नाम कश्चन पूर्वपक्षः स्यात् अत्र, यद्भोः यथा कर्मण्यण् इत्यत्र कर्मणि इत्यनेन कर्मन् इति शब्दः न गृह्यते, परन्तु तत्रोपपदं सप्तमी स्थम् इति अनुशासनद्वारा तत्र कर्मपदम् उपपदरूपं स्वीक्रियते। तद्वत् प्रकृते अपि कर्म उपपदं स्वीक्रियताम्, एवं खलु? परन्तु तथा न, तथा किमर्थं? काचित् युक्तिः अस्ति अत्र। पश्यन्तु, अत्र व्याख्याता कथयति उपयोगिविषयम्। कर्मणि इति अनुवृत्तौ पुनः कर्मग्रहणं तु कर्मशब्दस्वरूपग्रहणार्थम् इति। नाम कर्मण्यण इत्यतः कर्मणि इत्येतस्य पदस्य अनुवर्तनं भवत्येव खलु। अतः पुनः अस्मिन् सूत्रे कर्मणि इति एतस्य पदस्य ग्रहणं नापेक्षितं खलु। धृतौ एतावदेव कर्तव्यं सूत्रम्। यदि अत्र सूत्रकारस्य कर्मणि इत्यनेन कर्म इति किञ्चन कुम्भं करोति इत्यादिषु यथा कुम्भं ग्रामम् इत्यादि किमपि द्वितीयान्तम् उपपदं यदि विवक्षितम् अभविष्यत्, तर्हि वृथा अत्र कर्मणि इति पदं किमर्थम् अपठिष्यत्? हम्म? तथापि पठितवान्। अतः कर्मणि इति तस्य पाठस्य अत्र करणम् एतं विषयं ज्ञापयति यत् कर्म कर्मणि इत्यनेन प्रकृते कर्मन् इति मूलशब्दः ग्राह्यः। मूलशब्दस्य यत् रूपं भवति तत् ग्राह्यम्। एषः सिद्धान्तस्य विषयः भवति। तर्हि अतएव सूत्रार्थः कथं कृतः? कर्मशब्दे उपपदे इति। इति सूत्रकारस्य आशयं समालोच्य एवं सूत्रार्थं कृतवान् अस्ति। कर्मण्युपपदे इति नोक्तवान्, परन्तु कर्मशब्दे उपपदे नाम कर्मन् इति यः शब्दः अस्ति क अ ऋ म अ न इति वर्णानुपूर्वियुक्तः यः कर्मन् इति शब्दः सः अत्र ग्राह्यः इति भावः। तर्हि कर्मशब्दे उपपदे करोतेष्टः स्यात् नाम कृ धातुः यः अस्ति तस्मात् टप् प्रत्ययः भवति भृतौ, अर्थात् अत्र उक्तः अस्ति भृत्यर्थे गम्यमाने। भृतिः भवति वेतनं। यदा वयं कुत्रचित् कार्यं कृत्वा वेतनं स्वीकुर्मः तदा। एवम् अस्य सूत्रस्य एषः अर्थः भवति। आं वदतु महोदय। नमस्कारः महोदय। आम्, तत्र कर्मशब्दः उपपदार्थे नास्ति इति एव विवक्षा अस्ति किल? आम्, कर्म आम्। तावदेव किल अस्ति? न न न न हा, कर्मन् इति शब्दः एव अत्र उपपदार्थे प्रयुज्यते। नाम कर्मन् एव उपपदं भवतु इति प्रयुज्यते। कर्तुरीप्सिततमं कर्म इत्यनेन ग्रामं कुम्भम् इत्यादीनि यानि अन्यानि कर्माणि तानि अत्र न स्वीक्रियन्ते इति भावः।
पुनः वदति वा महोदय एकवारम्? कर्मन् इति यः हम्म, नकारान्तः शब्दः, अस्तु। सः एकः एव अत्र उपपदत्वेन स्वीक्रियते। सः अस्तु। सः एव अत्र उपपदं भवतु। आ, तो कर्मण्यण इत्यादिषु यथा उच्यते, नाम कर्तुरीप्सितमं कर्म इत्यनेन यत् कर्म उक्तं तत्तु हम्म, किमपि भवितुमर्हति। तानि तु अस्मिन् जगति अस्मिन् शब्दलोके असङ्ख्याकानि भवितुमर्हन्ति। यथा कुम्भं करोति इति कुम्भकारः, तत्र कुम्भम् इति कर्मपदम् अस्ति। तादृश तस्य उपपदत्वं भवति। कथं? तत्र उपपदं सप्तमे स्थं कर्मण्यण इति ओके। द्वाभ्यां अस्तु अस्तु। शास्त्राभ्याम्। तर्हि तद्वत् अत्र नास्ति। अत्र तु कर्मन् इति शब्दः यः अस्ति सः ग्राह्यः। तत् अस्तु। कथं ज्ञायते? तद् एवं ज्ञायते यत् कर्मण्यण इत्यतः कर्मणि इति आगच्छेदेव खलु। तर्हि अस्तु। प्रकृते कर्मणि इति पदस्य ग्रहणं कुतः इति चेत् तस्य यत् रूपं वर्तते तस्य ग्रहणार्थं, न तु कर्तुरीप्सितमं। यद्यपि यद्यपि अ, तत्र कर्म करोति इत्यादिषु कर्मन् इत्यस्यापि कर्तुरीप्सितमं कर्म कर्म इत्यनेन कर्मत्वं भविष्यति। परन्तु कर्मणि इति ग्रहणेन कर्मन् एतस्य एव ग्रहणम् इतरेषाम् अन्येषां सर्वेषामपि कर्मपदानां व्यावर्तनं भवति। नाम ते निवृत्ताः भवन्ति, तेन अत्र गृह्यन्ते इति भावः। इत्युक्ते कर्मार्थे नास्ति, परन्तु कर्मशब्दः एव स्वीकृतः इति एव अस्ति किल? वस्तुतः कर्म कर्म अपि अस्ति। यथा विग्रहः कथं करणीयं? कर्म करोति इति कर्मकरः, एवं खलु विग्रहः करणीयः। तत्र कर्म ओके। इति द्वितीयान्तमेव। कर्म हम्म, कर्मणि कर्माणि कर्म कर्मणि कर्माणि। परन्तु अपि च कर्तुरीप्सितं कर्म इत्यनेन तस्य कर्मसंज्ञा अपि अस्ति एव कर्मन् शब्दस्य। अस्तु। हम्म, रामः कर्म करोति ओके। इति अस्तु। वाक्ये हम्म, कर्मपदं किम् इति चेत् कर्मन् कर्म इत्येव। यथा रामः देवालयं, रामः ग्रामं गच्छति इत्यादिषु रामः यथा कर्मपदं, तद्वत् रामः कर्म करोति इति वाक्ये कर्मशब्दः एव कर्मपदम्। तद्वत् प्रकृते अपि कर्म करोति इति कर्मकरः इत्यादिषु अपि कर्मशब्दः एव कर्मपदं। तद् हम्म, उपपदमपि अस्ति, उपपदमपि अस्ति। कर्मशब्दः च अस्ति, अपि च तत् कर्तुरीप्सितं कर्म इत्यनेन उक्तं कर्म अपि अस्ति। ओ सर्वम् अस्ति एवम्। तत्। अस्तु अस्तु। परन्तु अवगतम्। भेदः एषः यत् अत्र अस्मिन् सूत्रे कर्मन् इति उपपदम् एव ग्राह्यं। तदतिरिच्य अन्यानि यानि उपपदानि कर्म संज्ञकानि सन्ति तानि न ग्राह्याणि। कर्मन् इति कर्मसंज्ञकम् उपपदम् एव ग्राह्यम् इति कथनाय अस्मिन् सूत्रे कर्मणि इति पाठः कृतः। एषः नियमलक्षणमुच्यते खलु। सिद्धे सति सत्यम्। आरभ्यमाणः विधिः नियमाय भवति। तर्हि यदि कर्मोपपद्दता एव अत्र अपेक्षिता स्यात्, नाम सामान्यतया सर्वाणि अपि कर्मपदानि यदि अत्र भृत्यर्थे गम्यमाने अपेक्षितान्यभविष्यन् तत्तु कर्मण्यनित्यनेन निवृत्त्यैव खलु सिद्ध्यति स्म। सिद्धे सति पुनरपि अत्र कर्मणि ग्रहणं कृतम् इति चेत् कुतः? कश्चन नियमः विवक्षितः अस्ति सूत्रकारस्य। सः एषः एव नियमः यत् कर्मशब्दे उपपदे करोतेः टप् प्रत्ययः भवति इति। अस्तु महोदय, धन्यवादः। अवगतं महोदय। ततः रूपं साध्यते। भृतिः इत्यस्य अर्थः मया उक्तः एव। वेतनं। क्वचित् वयं कार्यं कृत्वा अथवा कश्चन कार्यं कृत्वा तत्र धनं स्वीकरोति। अहम् एतावत् कार्यं कृतवान्, धनं अतः अ, मम एतावत् धनं भवति, अथवा मम गृहमागत्य एतावत् कार्यं करोतु, अथवा कस्मिंश्चिदपि कर्मणि। तर्हि तस्य कृते यद् धनं दीयते भृतित्वेन तत् वेतनम् इति भवति। भृत्य कर्म भवति का धृतिः इति। हम्म। कर्मकरः धृतकः।
no? तर्हि कर्मन् कर्म करोति इति कर्मकरः कर्म करोति इति विग्रहे कर्मन् इति उपपदे कृ इति धातोः टप् प्रत्ययः तस्य अकारः अवशिष्यते किञ्च कृ धातोः सार्वधातुकार्धातुकेतनेन गुणः भवति कर्मन् कर ततः नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपश्चापि भवति कर्म कर विभक्तिकार्ये कृते कर्मकरः इति रूपं सिद्धं भवति ततः कर्मकारः इति अपि प्रयोगः भवति परन्तु तस्य अर्थः कश्चन अन्यः भवति तत्र भृत्यर्थः न भवति यथा उदाहरणाय अहं मम गृहे किञ्चन कर्म करोमि तत्तु स्वार्थे अस्ति खलु नाम आत्मार्थे अस्ति खलु गृहे मार्जनं पात्रप्रक्षालनम् अथवा किमपि स्वाध्यायकर्म वा म्, तत्र देवार्चनकर्म वा किमपि तत्र मया कस्माच्चित् वेतनं न प्राप्यमाणम् अस्ति अतः भृतिप्रसङ्गः तत्र नास्ति अहं भृतकः नास्मि भृतकः नाम जो कोई नौकरी में लगा है कोई सर्वेंट कोई नौकर म्, अ, तथा अहं कर्म न कुर्वन्नस्मि वयं यत्र कुत्र कुतश्चिदपि वेतनं प्राप्नुमः यदि तर्हि तत्र भृति भृतित्वविवक्षा भवति यदि वेतनप्रसङ्गः तर्हि सम्यक् दक्षिणाप्रसङ्गः भिन्नः परन्तु यदि कुत्रचित् वेतनबुद्धिं कृत्वा वयं कर्म कुर्मः तर्हि फिर हम उसके नौकर हैं हम उसके भृत्य हैं जो हमें वेतन दे रहा है वेतन दे रहा है अतः हम कर्म कर रहे हैं इसलिए हम कर्म कर हुए परंतु यदि तो तत्र भृतिप्रसङ्गः नास्ति स्वतन्त्रकर्म क्वचित् क्रियमाणं वर्तते स्वस्मै आत्मार्थे तर्हि तत्र एषः टप् प्रत्ययः न भविष्यति अपि तु अण् प्रत्ययः एव भविष्यति कर्मण्यण् इत्यनेन अतः कर्म कारः अण् प्रत्ययः सति तु अचण्यणिति इत्यनेन ऋ स्थाने तत्र आर् इति वृद्धिः भवति उरुण्डपरः इति द्वारा इति च भवन्तः जानन्ति एव अतः तदाचित् कर्मकारः इति प्रयोगः सिद्धः भवति स्त्रीलिङ्गे उभयत्रापि ङी प्रत्ययः भविष्यति मान्यः कर्मकर इति शब्दः टप् प्रत्ययान्तः अतः टिड्ढाणय द्वयसजतघ्नय मात्रचितय पठक्टङ्कैङ्कुरपः इत्यनेन ङी भविष्यति अतः स्त्रीलिङ्गे कर्मकरी इत्येव प्रयोगः कर्तव्यः यदि भृत्यर्थः अस्ति यदि भृत्यर्थः नास्ति तर्हि अहं काचित् महिला या अस्मि गृहे स्वस्य कृते एव कार्यं करोमि तर्हि तु अहं कर्मकारी भविष्यामि पुल्लिङ्गे चेत् कर्मकारः भविष्यामि एवं रीत्या तत्र विवेकः करणीयः शब्दप्रयोगे मन्ये अस्य सूत्रस्य विशेषः भवद्भिः अवगतः स्यात् इदानीं वयम् अग्रिमसूत्रं प्रति गच्छामः कोऽपि प्रश्नः यदि अस्ति प्रष्टुं शक्यते महोदय आम् यदि भृत्यर्थे नास्ति तत्र कर्मकरी भवति वा कर्मकारा भवति वा टाप् भवति वा नी नैव तत्र रि एव भविष्यति यत् अणकृतः कर्मण्यण इत्यनेन हा कर्मण्यम् अण्णन्तेभ्यः अपि अस्तु ङीपेव टिड्ढाण् टिड् टित् ढ अण् तत्र ओ आदिषु अण् अपि पठितः अतः टिड्ढाणय द्वयसजित्यादिद्वारा ङीप् हा भविष्यति अतः कर्मकारी इत्येव प्रयोक्तव्यम् तर्हि भृत्यर्थे यदि स्त्री अस्ति तर्हि तु कर्मकरी भृत्यर्थे नास्ति अपि कर्मकरी एव भवति वा भृत्यर्थः अस्ति तर्हि तु कर्मकरी एव भविष्यति खलु टप् प्रत्यये सति हा सत्यं भृत्यर्थे नास्ति अपि कर्मकरी एव भवति अण् नैव प्रत्यये नैव भृत्यर्थः यदि नास्ति तर्हि तु कर्मकारी इति भविष्यति खलु
कर्मकारी भवति। ओ एवम्, अस्तु अस्तु, यथा दीर्घः भवती भवति। यदि गृहे हम्म, स्वकीयं कार्यं करोति अथवा समाजकार्यं करोति तत्र धनं न स्वीकरोति तर्हि भवती कर्मकारी। यदि वेतनं स्वीकृत्य कस्यचित् किमपि कर्म करोति तर्हि भवती कर्मकरी। एवमेव हा हा सर्वत्र स्त्रीलिङ्गे अवगन्तव्यम्। नकारेण आदिवृद्धिः भवति इति, कार्यकारी इति। अणित्वात् अचुण्यणिति इत्युक्तम्। ओ अस्तु, तर्हि कर्मकरी कर्मकारी इति रूपद्वयम्। ओके। आम् आम् वृत्त्यर्थे एकं, वृत्त्यर्थे नास्ति तर्हि कर्मकारी इति भवति। आम् अस्तु। आम् आम् तथा। अग्रे सूत्रमस्ति। टप्रत्ययस्य निषेधः अस्ति अग्रे। न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु इति। एतत् तत्र न इति अव्ययपदमस्ति। शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु इति सप्तम्यन्तम् अस्ति। सप्तमी विभक्तेः बहुवचनान्तम् अस्ति। तत्र क्रियो हेतुताच्छील्यानुलोम्येषु इति अधिकारः अत्र सम्बद्धः भवत्येव। चरेष्टः इत्यतः टः इति अनुवर्तते। अपि च सुपिस्थः इत्यतः सुपि, कर्मण्यण् इत्यतः कर्मणि। एतेषां पदानामपि अनुवृत्तिः भवति। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बद्धाः भवन्ति। तत्र समस्तपदमस्ति, तस्य विच्छेदः वक्तव्यः, अन्यथा पूर्णतया अर्थः न ज्ञायते। शब्दश्च श्लोकश्च कालहश्च गाथा च वैरञ्च चाटुश्च सूत्रञ्च अथवा सूत्रश्च। सूत्रशब्दः उभयलिङ्गी अस्ति, पुल्लिङ्गेपि अस्ति नपुंसकलिङ्गेपि अस्ति। व्यवहारः प्रसिद्धः नपुंसकलिङ्गे एव अस्ति। मन्त्रश्च पदञ्च। शब्दश्लोककलहगाथावैरचाटुसूत्रमन्त्रपदानि तेषु शब्दश्लोककलहगाथावैरचाटुसूत्रमन्त्रपदेषु इत्येवम् इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। तत्र सूत्रार्थं पश्यन्तु। सप्तम्यन्तं पदमस्ति खलु एतत्, अतः तत्रोपपदं सप्तमी स्थमिति न्यायेन एतानि सर्वाणि अपि उपपदकोटौ प्रविशन्ति। नाम अत्र शब्द श्लोक कलह गाथा वैर चाटु सूत्र मन्त्र पद, एते ये नव शब्दाः पठिताः सन्ति एते उपपदत्वेन अत्र विवक्षिताः सन्ति। अत एव उक्तम् एषु। एषु नाम एषु शब्दादिषु उपपदेषु सत्सु इति भावः। क्रियः टः न, नाम कृञ् इति धातोः टप् प्रत्ययः न भवति सर्वत्रापि। अत्र येषु शब्दादिषु उपपदेषु सत्सु क्रियो हेतुताच्छील्यानुलोमेषु इत्यनेन सूत्रेण टप् प्रत्ययः प्राप्तः भवति। तस्य अत्र साक्षात् निषेधः कृतः। न न शब्दश्लोक इत्यादि सूत्रे न इति उक्त्वा तदेव अग्रे कथयन्नस्ति। हेत्वादिषु प्राप्तः प्रतिषिध्यते इति चेत् कः प्राप्तः प्रतिषिध्यते? टः। हेत्वादिषु अर्थेषु प्राप्तः यः टप् प्रत्ययः सः टप् प्रत्ययः अत्र प्रतिषिध्यते, नाम तस्य प्रतिषेधः क्रियते, नाम निषेधः क्रियते इति भावः। अन्यानि उदाहरणानि अध्येतारः स्वयमेव साधयिष्यति। अहं तु एकम् उदाहरणं प्रदाय अग्रिमं सूत्रं प्रति गमिष्यामि इति बुद्ध्या भट्टोजिदीक्षितः कथयति। शब्दकार इत्यादि नाम शब्दं करोति। तदेव त्रयः अर्थाः अत्र।
ताच्छील्य हेतुताच्छील्यानुलोम हेतुताच्छील्यानुलोमेषु हेत्वर्थे गम्यमाने ताच्छील्यार्थे गम्यमाने आनुलोम्यार्थे गम्यमाने। तत्सर्वं पूर्वम् अस्माभिः विस्तरेण विचारितमेव। तर्हि शब्दं करोति इत्यर्थे क्रियाहेतुताच्छील्यानुलोमेषु इत्यनेन टप् प्रत्ययस्य अत्र प्रवृत्तिः यदि स्यात् तर्हि तु शब्दकारः इति अनिष्टम् उदाहरणं स्यात्। अत एव तत्र निषेधः न शब्दश्लोक इत्यादि सूत्रद्वारा क्रियते। अतः प्रत्ययस्य निषेधे अधुना पुनः अणप्रत्ययस्य प्रसक्तिः भवति। यतः कस्यचित् अपवादः अथवा बाधकः मार्गात् अपसृतः यदि अपगतो वा यदि तर्हि अग्रे गन्तुं शक्यते खलु। सा लोकेऽपि पश्यामः, अग्रे इदानीं ट्राफिक् जाम् मध्ये स्मः, तत्र मम अग्रे गन्तुं बाधा अग्रे विद्यमानेन वाहनेन कृता वर्तते। तद् वाहनं यदि अपसृतम् अपगतं तर्हि मया अग्रे गन्तुं शक्यते खलु। एवमेव अत्रापि यदा टप्रत्ययस्य बाधः टप्रत्ययस्य निषेधः कृतः न शब्द इत्यादि सूत्रद्वारा तर्हि टप्रत्ययस्य अधुना अवकाशः नास्ति, प्रसङ्गः नास्ति, तस्य निषेधः जातः, अधुना सः अग्रे नास्ति। नास्ति चेत् कर्मण्येन इत्यनेन सूत्रेण अधुना अणप्रत्ययः भवितुमर्हति। अतः शब्द कृ अण् अचुण्यणिति इत्यनेन वृद्धिः पूर्वदेव शब्द कार इति रूपं सिद्धं भवति। विभक्तिकार्ये कृते शब्दकारः शब्दं करोति इति शब्दकारः। एवमेव श्लोकं करोति इति श्लोककारः, कलहं करोति इति कलहकारः, गाथां करोति इति गाथाकारः, वैरं करोति इति वैरकारः, चाटुं करोति इति चाटुकारः इति वदामः खलु। नाम यः पैशून्यम अत्र नाम हिंदी में बोलते हैं चापलूस, जो चापलूसी करता है, हृदय में कुछ और है और वाणी में कुछ और है, व्यवहार में कुछ और है, एतादृशः चाटुकारः उच्यन्ते। तर्हि चाटुं करोति चाटुकार, सूत्रं करोति इति सूत्रकारः, प्रसिद्धः प्रयोगः श्रुतः स्यात् भवद्भिः। सूत्रकारः तु एवं कथयति, तथा कथयति, सूत्रकारेण एवम् उक्तम्। तर्हि अत्र पश्यन्तु एवं सिद्ध्यति मन्त्रकारः, मन्त्रकाराः ऋषयः, पदकारः एषः अपि प्रसिद्धः प्रयोगः अस्ति, यः वैदिके वाङ्मये प्रयुज्यते। समीचीनं मन्ये। अत्र बहु विशेषः नास्ति, केवलः निषेधः एव अस्ति, सः अस्माभिः अवगन्तव्यः। महोदय एकं आम् प्रश्नं पृच्छामि वा? आं वदन्तु। तत्र हेत्वादि अर्थे प्राप्ते इति कथं ज्ञायते? हेत्वादिषु प्राप्तः प्रतिषिध्यते इति उक्तं, कथं ज्ञायते हेत्वादि अर्थे इति अस्ति इति? यतोहि तत्र कर्मणीयम् इति सामान्यतः अण् प्रत्ययः भवति एव। तर्हि अण् प्रत्ययस्य कः अपवादः खलु हेतुताच्छील्यानुलोमेषु। आ, कथं तत्र तु ज्ञायते नाम तत्तु प्रयोक्तरी अस्ति, प्रयोक्ता तेषु अर्थेषु प्रयोक्तुम् इच्छति खलु। आम्, हेत्वार्थे इत्युक्ते हेतुः प्रयोजनम् इति पूर्वं पठितं, ताच्छील्यं स्वभावः इत्यपि पूर्वं पठितम्, तत् क्रयो हेतु ताच्छील्यम्। आनुलोम्यम् इत्यपि पूर्वं पठितम्। सत्यं, परन्तु मम मम यदि ते प्रश्नः। अर्थाः न सन्ति, हम्म। यदि हेत्वादयः अर्थाः न सन्ति, एतान् त्रीन् अर्थान् विहाय अन्यः कोऽपि अर्थः यदि अस्ति तर्हि तु अण् भवितुमर्हति, तर्हि क्षम्यतां टप् प्रत्ययः भवितुमर्हति, तर्हि शब्दकरः श्लोककरः इत्यादीनि उदाहरणानि अपि भवितुमर्हन्ति। परन्तु प्रायशः शब्दश्लोकादिषु उपपदेषु अथवा एतेषु शब्दादिषु उपपदेषु क्रियधातोः अ, तत्र नाम प्रयोगः यः अस्ति सः हेत्वादिषु एव दृश्यते। वाङ्मये हेतुताच्छील्यानुलोम्यार्थाः ये सन्ति तान् अर्थान् विहाय वाङ्मये प्रयोगः कृतः न दृश्यते। आम् अस्माभिः यदि कश्चन अर्थः प्रकल्प्यते तर्हि निश्चयेन तत्र टप् प्रत्ययः भवितुमर्हति। हेत्वादिषु अर्थेषु सत्सु एव न, कथं ज्ञायते इति भवत्या पृष्टं खलु। ज्ञातव्यमिति नास्ति,
हेत्वादीनां विवक्षायां गम्यमानायाम् एतत् सर्वं क्वचित् हेत्वादिप्रसङ्गे सति तत्र एव टप् प्रत्ययस्य बाधं कृत्वा अण् प्रत्ययः भवति। क्षन्तव्य, टप् प्रत्ययस्य निषेधः भवति, अतः अण् एव भवति इति भावः। अस्तु, तर्हि तत्र कर्मणि यन् इत्यस्य कुम्भकारः इति अस्ति, तत्र हेत्वार्थे इति नास्ति इति कथं वक्तव्यम् इति मया न अवगम्यते तत्र। तत्र हेत्वादीन् विहाय तत्र अन्यः एव वक्तव्यः, अन्यथा तत्र एतेन क्रियहेत्वाचिल्यन् लोमेषु इत्यनेन टप् प्रत्ययः स्यात्। कुम्भं करोति इति कुम्भकारः, नाम तत्र सामान्यतया हेतुः नाम कारणार्थः अपि न भवति, स्वभावार्थोऽपि न भवति, अथवा तस्य भिन्नार्थोऽपि नाम आनुलोम्यार्थोऽपि न भवति। एतद् अर्थत्रयं विहाय अन्यः एव अर्थः तत्र भवति। अन्यः कः अर्थः इति चेत् एकेपि अवशिष्टाः अर्थाः, नाम सामान्यतया उच्यते कुम्भं यः करोति, यः निर्माति, सः तत्र कुम्भकारः भवति। तत्र हेतुत्वस्य, आनुलोम्यस्य अथवा एतस्य किं ताच्छील्यार्थस्य च विवक्षा न भवति। अतः तत्र अण्। यथा तु हेत्वादीनां त्रयाणाम् अर्थानां विवक्षा भवति तदा तु टप् प्रत्ययः एव। इति एवं तत्र समन्वयः। प्रायः प्रायः एतेषु अर्थेषु श्लोककारः इति तेषां हेतुत्वम् अस्ति इति हा मत्वा हा कलहकारः, गाथाकारः, हा इदानीं कुम्भकारः इत्यस्मिन् हेत्वार्थे नास्ति इति प्रायः श्लोकस्य हेतुः अस्ति श्लोककारः, न जाने, परन्तु तत्र मम चिन्तनमेवमस्ति, तत्र कथं ज्ञायते तत्र हेत्वार्थे अस्ति एते शब्दाः इति। प्रसङ्गानुरोधेन एव, अस्तु अस्तु। प्रसङ्गानुरोधेन एव प्रवर्तनीयमिति अहं चिन्तयामि। यद्यपि कुम्भं कश्चन कुर्वन् अस्ति यदि, तर्हि वस्तुतः हेतुः तु भवत्येव खलु, हेतुं विना तदेव मम अपि प्रश्नः कश्चन जातः, कथं प्रवर्तते वा इति। हेतुं विना कश्चन प्रवर्तते वा इति। हा हेतु, हा अस्तु, स प्रवर्तेत न वा चिन्ता नास्ति, परन्तु हेतु नाम कारणं खलु। तदेव अस्ति वा, कुम्भकारः अपि कुम्भं करोति, यः कुम्भकारः सः हेतुः भवति एव किल। एक तस्य उदाहरणानि एकवारं पुनः पश्यामः। कानि उदाहरणानि दृष्टानि आसन् क्रियाहेतुताच्छील्यानुलोमेषु इत्यत्र क्षणम्। क्रियाहेतुताच्छील्यानुलोमेषु सिद्धान्तः। अतः यशस्करी विद्या नाम विद्या या अस्ति, सा यशसः करणे हेतुः अस्ति। यश को करने में विद्या हेतु है। ताच्छील्य श्राद्धं कर्तुं यस्य स्वभावः भवति सः श्राद्धकरः। आनुलोम्यम्, आनुलोम्यं नाम अङ्गीकारः इति पठितमासीत् खलु। आनुलोम्यशब्दस्य कश्चन अर्थः उक्तः आसीत् मया। काशिकायां स्यात् आनुलोम्यार्थः। पश्यन्तु, ताच्छील्यम् अनुकूलता, आनुलोम्यम् अनुकूलता, सम्यक्। निर्वचनं वचनकरः नाम अनुकूलः, अनुकूलं वचनम् एतत्। अनुकूलं वचनं करोति इति वचनकरः इति। तर्हि कुम्भं करोति इति कुम्भकारः। हा, तर्हि यशस्करी विद्या इति उच्यते खलु। अत्र विद्या हेतुः अस्ति। कुम्भकारः इत्यत्र हेतुः चिन्तनीयः, कश्चन कल्पनीयः अस्माभिः। अस्माकं प्रश्नस्य समाधानार्थं कञ्चन हेतुं कारणं कल्पयामः। कुम्भकारः तत्र अ, चिन्तयन्तु, भवन्तः अपि चिन्तयन्तु। यथा यशस्करी विद्या भवति, तर्हि कुम्भकारः तु कश्चन जनः एव भविष्यति खलु। कुम्भकारः देवदत्तः इति।
तर्हि यथा यशसः करणे विद्या कारणमस्ति नाम हेतुः अस्ति, तद्वत् कुम्भस्य करणे तत्र देवदत्तः कारणमस्ति इति वा? सम्यक् वदामि वा? न श्रुतं महोदय, पुनः वदति वा कृपया? अरे भाई, यथा यशस्करी विद्या इत्यत्र विद्या इति कारणमस्ति खलु यशसः, आम् सत्यम्। तद्वत् कुम्भकारः इत्यत्र नाम किमपि कारणम् अस्माभिः चिन्तनीयम् इति वदन्नस्मि। तर्हि चिन्तयामः किमपि एकं, किं तत् भवितुमर्हति? यदा कुम्भकारः कः? देवदत्तादिः एव कश्चन भवितुमर्हति खलु। हरि ओम्। श्रूयते महोदय, श्रूयते हा, किञ्चित् कष्टम्। तर्हि कुम्भकारः देवदत्तः इति यदि कथयामः, तर्हि कारणं तत्र नाम यद्यपि घटस्य निर्माणे कारणानि बहूनि भवन्ति, मृत्तिका अस्ति, कुलालः अस्ति, दण्डः अस्ति, हा? एतादृशानि कारणानि अन्यानि परन्तु देवदत्तः अपि स्वयमपि कारणमस्ति खलु। देवदत्तः न स्यात् तर्हि घटस्य निर्माणं कथं स्यात्? समीचीनम्। परन्तु तत्र यः प्रश्नः भवत्या कृतः तत्र अहम् एवं समन्वयनं पश्यामि। शृणोति असि खलु, अस्ति खलु? आं महोदय, तत्र कर्मणि यन् इत्यस्मिन् महाभाष्ये हम्म। एकवारं पठ्यते वा? तत्रापि द्रक्ष्यामि एकक्षणम्। तर्हि अत्र यत् कर्म अस्ति तस्य विवक्षा न क्रियते तावदेव। सामान्यवचनं क्रियते, कुम्भं करोति इति कुम्भकारः। नाम हेतुः यत् वर्तते तस्य विवक्षा न क्रियते, न च ताच्छील्यस्य विवक्षा क्रियते। तच्छीलता अपि भवितुमर्हति खलु, कुम्भं कर्तुं यस्य शीलं स्वभावः यथा श्राद्धकरः, परन्तु एक ताच्छील्यविवक्षा न क्रियते। एवम् अनुलोमे विवक्षा न क्रियते। विवक्षाभावात् ते त्रयः अर्थाः तत्र प्रसङ्गानुरोधेन न भवन्ति। नाम विवक्षायाः अकारणात् विवक्षा न क्रियते इत्यतः, अतः तत्र अण् भवति। यत्र हेत्वादीनां साक्षात् विवक्षा क्रियते तदा तत्र टप् प्रत्ययः भवेत् इति चिन्तयामि। हा, भाष्ये किं दृष्टवती भवती? भाष्ये कर्मणि यन् इत्यस्मिन् सूत्रे अस्मिन् नास्ति, सूत्रे अत्र अत्र नास्ति। अत्र नास्ति, कर्मणि यन् इत्यस्मिन् सूत्रे। कर्मण्यनिति वा? हा, तत्र महाभाष्ये द्वितीयवाक्यमस्ति एकम्। कर्मणि निवर्त्यमान विक्रियमाण इति वक्तव्यम्। इहमाभूत आदित्यं पश्यति हिमन्तं शृणोमि ग्रातिवार्तिकम्। कर्मणि निवर्त्यमान विक्रियमाणे इति चेत् वेदाध्ययनानां यादे उपसङ्ख्यानं करणीयं। कर्मणि निवर्त्यमान विक्रियमाण इति चेत् वेदाध्यायः चर्चापाठः तत्र शब्दः। कर्मणि निवर्त्यमान विक्रियमाण इति वक्तव्यम् इति उक्तम्। तत्र चतुर्धारः द्वारपालः। अत्र कर्मण्यानि इत्यत्रापि कश्चन विचारः कृतः आसीत् खलु, कौमुद्यामपि एतादृशः एव विचारः। हम्म। किमासीत् वशपदे? काशिकायाम् एकवारं पश्यति वा? त्रिविधं कर्म इति उक्तं, निवर्त्यं विकार्यं प्राप्यं चेति इति मया न अवगतं भवत्या वदन्तु। निवर्त्यं विकार्यं प्राप्यम् एतत् सर्वं भूषणसारादिषु अपि चर्च्यते। सर्वत्र कर्मण्युपपदे धातोः अणप्रत्यय, आण् प्रत्ययः भवति नाम इत्युक्ते कर्मणः त्रैविध्यं यत् उक्तं तादृशं सर्वविधमपि यत्र कर्म उच्यते सर्वत्र। इदानीम् एतत् सर्वम् अवगन्तुं सोदाहरणम् एतत् आगच्छति कदाचित् प्रसङ्गानुरोधेन विचारयिष्यामि। तद् एतत् त्रिविधमपि कर्म यद् वर्तते तादृश सर्वस्मिन् अपि कर्मणि सति कर्मण्युपपदे सति धातोः अण् प्रत्ययः भवति। निर्वर्त्यं निर्वृत्तिः नाम निर्माणम् इति उच्यते। कुम्भं करोति विकार्यं नाम यत्र कश्चन प्रकृतितः विकृतिं
प्राप्नुवन् भवति कश्चन पदार्थः, सा तत् कर्म विकार्यम् इत्युच्यते। प्राप्यं वेदाध्यायः, अत्र वेदस्य वेदज्ञानस्य प्राप्तिः जायमाना भवति इत्यादि एवं विद्यते। तत्र तु क्लेशः नास्ति। परन्तु अपि च कौमुद्यामपि उक्तम् अत्र पश्यतु, तत्र एकः विषयः आदित्यं पश्यति इत्यादौ अभिधानान्न, नाम इत्यादौ आदित्यदार्शः इति प्रयोगः अन्यथा स्यात् दृशधातोः। तत्र अभिधानात् न भग्नौ सर्वत्र प्रवृत्तिः न भवति इत्युच्यते। अस्तु, अनयोः द्वयोः अपि यत् कर्मत्रैविध्यं भवत्या परिगण्यमानमस्ति, मया च एतद् यदुच्यमानमस्ति, तयोः भवत्या पूर्वम् उत्थापितेन प्रश्नेन सह सम्बन्धः नास्ति। अहं वदामि अत्र यत् सद्यः मम बुद्धौ उपतिष्ठते, अत्र इतोपि चिन्तनं कर्तुं शक्नुमः। एतदेव अस्ति, यदा अस्तु अङ्गीकुर्मः कुम्भं करोति इत्यादिषु तत्र हेत्वादयः भवितुमर्हन्ति, भवन्ति एव च। हेतुत्वं ताच्छील्यत्वम् अपि च किम् आनुलोम्यत्वं भवन्ति एव, परन्तु आचार्य, अहं किञ्चित् वक्तुमिच्छामि, वदामि वा? वदतु। यदि देवदत्तः अन्यस्य कृते कुम्भं करोति, आ, स कुम्भकारः भवति। यदि देवदत्तः स्वस्य कृते, हेतु अस्ति खलु तत्र, कुम्भं करोति चेत् कुम्भकरः भवति इति नास्ति मम अभिप्रायः। नास्ति नास्ति, तथा नास्ति। यत् हेतुत्वं तु उभयत्र भवति। स्वस्मै करोति चेदपि सः हेतुभूतः एव, अन्यस्मै करोति चेदपि घटस्य निर्माणे सः हेतुभूतः एव खलु। यशस्करी विद्या इति वत् पश्यन्तु, यत्र मया तत्र अधुना उदाहरणं प्रदत्तमासीत् खलु। यशस्करी विद्या, तर्हि तत्र यशः करणे हेतुः विद्या अस्ति, विद्या अस्ति अतः यशः जायमानम् अस्ति। एवमेव कुम्भं कुम्भकारः इत्यत्र हेतुः कः भवितुमर्हति? ताच्छील्यत्वं किं भवितुमर्हति? ताच्छील्यं किं भवितुमर्हति? अपि च आनुलोम्यं किं भवितुमर्हति? एतत् सर्वं वयं तत्र तत्रापि कल्पयितुं शक्नुमः, विवक्षया तत्रापि आनेतुं शक्नुमः। परन्तु एवमस्ति, तत्र यावदहं चिन्तयामि अत्र सङ्गतिः भवद्भिः इतोपि आलोचनीया, तत्र इतोपि चिन्तनमन्थनं करणीयं। किं नाम, तत्र हेत्वादयः न विवक्षिताः यथा, तदा अण एव। हेत्वादयः यदि विवक्षितः तदा टप् प्रत्ययः। यतः हे हे हेत्वा किमस्ति तत्, क्रियो हेत्वादिषु, क्रियो हेतुताच्छील्यानुलोम्येषु, नाम कोऽर्थः? एतादृशेषु अर्थेषु गम्यमानेषु इति भावः। पश्यन्तु, च गम्यमाने एतस्य अर्थः कः? तदवगन्तव्यम्। नाम एतादृशस्य एतादृशे प्रसङ्गे गम्य अथवा एतादृश विवक्षायां यदा एतेषां प्रसङ्गः नास्ति अथवा एतेषां विवक्षा न क्रियते, तदा तत्र अण एव इति भावः। हेतुत्वविवक्षा यदि अस्ति तर्हि कुम्भकरः इति स्यात्। अग्रिमे अग्रिमाः यदि निषेधः तत्र न सन्ति, अग्रिमाः निषेधः नाम यथा एतदेव किं, न शब्दकलह, न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु, अस्मिन् निषेधे इदानीं हेत्वादयः सन्ति चेदपि, क्षन्तव्यः, शब्दं करोति इत्यादिषु हेत्वादयः सन्ति चेदपि साक्षात् निषेधः कृतः टप् प्रत्ययस्य। एवमेव तत्र कुम्भं करोति इत्यादिषु यदि कश्चन विशेषण अग्रे अपवादः पठितः अस्ति, सः भिन्नः विषयः। यदि अपवादः नास्ति तर्हि हेत्वादीनाम् अभावे, नाम हेत्वादिषु गम्यमानेषु तत्र टप् प्रत्ययः एव स्यात्। हेत्वादयः यदि न सन्ति तर्हि तु अण एव स्यात् खलु, कुम्भकारः इति अहं चिन्तयामि। इदानीम् अत्र इतोपि तर्कः भवितुमर्हति भवतां पक्षः, नाम मया उत्थापितस्य पक्षस्य निरासः, नाम खण्डनम्, अथवा खण्डनशब्दः सम्यक् नानुभूयते तर्हि तत्र पूर्वपक्षः। हा भोः, भवता एवम् उक्तं, कथमेवम् एतादृशमस्ति चेत् वयं चर्चां कर्तुं शक्नुमः। अञ्जि किं वदन्ति? तर्हि एते सूत्रकारः, सूत्रकारः
श्लोककारः एते हेत्वार्थे नास्ति इति एव अस्ति किल तत्र अन्ततो गत्वा। हाँ, परन्तु एतेषु उपपदेषु सत्सु न न हेत्वादयः सन्ति खलु तत्र। तथा कथ नास्ति न तत्र निषेधः कृतः न भवति। अरे निषेधः तु टप् प्रत्ययस्य कृतः, हेत्वादीनाम् अर्थानां न कृतः खलु। तत्तु विवक्षानुसारं भवति। यदा भवन्ति हेत्वादयः विवक्षिताः तदा टप् प्रत्ययः प्राप्तः सः न भवति, परन्तु अणेव भवति। तर्हि ओके टप्रत्ययो निषेधः कृतः परन्तु एते हेत्वार्थे सन्ति इत्येव वदन्ति किल सत्यं सत्यं। हेत्वादिषु प्राप्तः। हेत्वादिष्वर्थेष्वपि अत्र हम्म, भवत्येव। अस्तु अस्तु यद्यपि अस्तु हा हेत्वादिषु अर्थेषु टप् प्रत्ययः भवेत् इति कश्चन उत्सर्गः कृतः खलु। कः? क्रियहेतुताचिल्यनुलोमेषु अस्तु तस्य उत्सर्गस्य बाधः कृतः, तर्हि इदानीं हेत्वादिष्वपि अणः प्रसक्तिः भवत्येव। अस्तु अस्तु यशस्करी विद्या एते श्रद् श्राद्धकारः वचनकरः इति हेत्वादिषु अर्थे सन्ति। अतः टप् प्रत्ययः। अस्तु हम्म, अस्तु मम इतोपि स्पष्टता नास्ति कुम्भकारः इति किमर्थं तत् हेत्वार्थे तत्र नास्ति इति। हेत्वादयः तत्र हेत्वादयः न विवक्ष्यन्ते, अतः अण्। अस्तु पश्यामः एकवारम् अपि दृष्ट्वा अग्रिमकक्षायां पश्यामः। अस्तु, चिन्तयन्तु, हा तत्र पश्चात्। कथं ज्ञायते इत्येव मम विवक्षा इति आ, घटं करोति घटकारः वदामि वा घटकरः वदामि वा इत्येव घटं आ, करोति इत्यत्र घटकारः वक्तुं हा शक्यते। अतएव तत्र यदि हेतुविवक्षा आसीत् घटकरः अपि भवति वा। कदाचित् घटकरः। मम विवक्षा तु नास्ति किल परन्तु तत्र हा, परन्तु एतद् अत्र एषा अपि दृष्टिः स्थापनीया। अ, हेत्वादिषु प्रयोगस्य वाङ्मये अनभिधानं दृश्यते। इत्युक्ते अर्थात् अनभिधानम् इत्युक्ते नाम प्रयोगः न दृश्यते इति भावः। एवम् अस्तु विशेषेण हेत्वादिषु यत्र प्रयोगाः दृश्यन्ते तादृशानि कानिचन एव स्थलानि सन्ति, यथा यशस्करी विद्या इत्यादि। अतएव पश्यन्तु, कर्मण्यणिति उत्सर्गः अपि बहुत्र प्राप्तः। अधुनैव तत्र चर्चितं खलु, भवतां सविधे दर्शितं खलु। आम् आम् तत्र कौमुद्याम् उक्तम्, अभिधानान्न पुनः दर्शयामि। कर्मण्यण्, अत्र पश्य, अत्र पश्यन्। अरे क्या था वह, यही था नहीं था? हाँ काशिकायमस्ति हाँ, न न अत्रैव अस्ति। आदित्यं पश्यति इति। तर्हि अत्र एतत् सर्वं विस्तरेण चर्चितम्। आदित्य इति उपपदे सति दृशधातुः, पश्यति इत्यत्र कः धातुः? दृशधातुः। दृश्यधातु अनेनापि अण स्यात् खलु। तर्हि हम्म। आदित्यदार्शः इति रूपं स्यात्। यद्यपि सूत्रस्य प्राप्तिः अस्ति, सर्वमपि अस्ति, परन्तु तथा अभिधानं नास्ति, प्रयोगाः न सन्ति वाङ्मये। अतः कारणादेव तत्र अण् न भवति। तर्हि बहुत्र भवति एवम्। एतादृशस्थलेषु अस्माभिः बलात् एवं न चिन्तनीयम्, अरे भैया ऐसे भी हो जाए, ऐसे भी हो जाए, सः अपि प्रयोगः भविष्यति। एवमेव यथा भवती चिन्तयन्ती अस्ति खलु, कुम्भं करोति तु कुम्भकरः इति वदामि, हेत्वादीनाम् अविवक्षां कृत्वा। हेत्वादयः न विवक्षिताः सन्ति, करो तो चिंता नास्ति, परंतु तथा एक भाषा का एक स्ट्रक्चर होता है, एक प्रसिद्ध परिपाटी, प्रसिद्ध परंपरा होती है शब्द प्रयोग। तादृशः प्रयोगः कल्पयितुं शक्यन्ते, परन्तु तेषां तथा प्राचुर्येण अभिधानं न दृश्यते हेत्वादिषु अर्थेषु गम्यमानेषु। सामान्यतया एव प्रयोगः वाङ्मये दृश्यते, अतः कुम्भकारः इत्येव साधयेम। साधयितुं न शक्नोति, शक्यते, सर्वमपि शक्यते। बहुविधं पाणिनीयैः सूत्रैरेव तादृशाः लक्षशः कोटिशः शब्दाः तादृशाः आगन्तुम् अर्हन्ति बहिः, नाम तेषां निर्माणं भवितुम् अर्हति, ये वाङ्मये कदापि न श्रूयन्ते। परन्तु तत्र एतद् भट्टोजीदीक्षितः न कथयन् अस्ति, एतद् भाष्यस्य परम्परा अस्ति। एष भाष्ये सर्वत्र तत्र बहवः निषेधः करणीयः भो, तदपेक्षया अभिधानान् न भवति, नाम ऐसा वाङ्मय में अभिधान ही नहीं है। तद् वक्तुं ऋषयः समर्थाः भवन्ति, तेषां च अनुकरणम् अस्माभिः क्रियते, तावदेव।
एष अभिधानम् अस्ति नास्ति इत्यपि अस्माभिः किञ्चित् बुद्धिः स्थापनीया। सर्वं सर्वात्मना शास्त्रमेव सर्वस्यापि शब्दस्य अन्वाख्यानं विधानं निषेधं च करिष्यति इत्यपि न भवति। एवमपि अस्ति, तथा अस्ति। हाँ, यावच्छक्यम एक मार्गः दर्शितः शास्त्रेण। हाँ भैया, ऐसे है, ये शब्द परंपरा है, इस तरह चलो, इस तरह करो। ततोपि अग्रे चिन्तनानि सन्ति, तत्र एतादृशं चिन्तनं करणीयं भवति। अस्तु महोदय। न परन्तु एषः प्रश्नः भवत्याः उत्तमः, चिन्तनाय कश्चन अवसरः लब्धः। तत्र मया यथामति विचारितम्, अग्रे इतोपि कदाचित् अग्रे चर्चया बोधः अथवा समाधानान्तरम् अत्र आगच्छेत्। सम्यक्। अन्यः कोऽपि प्रश्नः मन्ये? तर्हि मङ्गलाचरणं कुर्मः किम्? ओ विश्वानि देव सवितर्तुरितानि परासो वा यत्पत्रं तन्न आसो वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैर्मुन्नैर्महर्षिभिरहृदिवन्तोऽष्टुभिर्गुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्ययार्थ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः न ऋषिभ्यो नभ्यो गुरुभ्यश्च नमो नमः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य चतुस्त्रिंशेष पाठः अस्माकं क्रमे सम्पन्नः वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य। अग्रिमे पाठे अग्रिमं सूत्रमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः।